ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिर्हरदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य वैदिकीं प्रक्रियां पठन्तः स्मः। अस्याः प्रक्रियायाः सप्तमस्य अध्यायस्य तत्र चतुर्थः पाठः अस्माकं क्रमे सम्पन्नः अभूत्। अत्र सर्वादौ अस्माभिः सूत्रं पठितं सनिं ससनिवांसम् इति। सनिम् इत्येतत् पूर्वात् सनतेः सनोतेर्वा क्वसोरिड् एत्वाभ्यासलोपाभावश्च निपात्यते इत्युक्तम्। अञ्जित्वाग्ने सनिन् ससनिवांसम् इत्येव उदाहरणं भवति अत्र। ततः वार्तिकं पठितं पावकादीनां छन्दसि प्रत्ययस्थात् कादित्वन्नेति वाच्यम् इति। तत्र हिरण्यवर्णाः शुचयः पावकाः, पावकाः इत्यत्र इत्थं न भवति, प्रत्ययस्थात् कात् इत्यादिना प्राप्तम् इत्थं निषिध्यते। तदनन्तरं सूत्रं पठितं घोर्लोपो लेटिपा। तत्र लेटिपरतः घुसञ्ज्ञकस्य अङ्गस्य लोपः भवति, अलोन्त्यपरिभाषया अन्त्यस्य भवति इति अर्थः दृष्टः। ददध्रत्नानि दाशुषे सोमो ददद्गन्धर्वाय यदग्निरग्नये ददात् इति तत्र इमानि उदाहरणानि दृष्टानि। ततः सूत्रं पठितं मीनादेर्निगमे। तत्र मीयधातोः ह्रस्वः भवति शितिपरतः निगमे अर्थात् वेदार्थे गम्यमाने, वेदविषये गम्यमाने शितिह्रस्वः इत्युक्तम्। प्रमिणन्ति व्रतानि लोके प्रमीणन्ति इति। तत्र वेदे तु ह्रस्वः प्रमिणन्ति, लोके तु दीर्घः तथैव भवति प्रमीणन्ति इति। ततः अस्तिसिजो पृक्ते इति व्यवस्थां स्मारयित्वा बहुलं छन्दसि इति वैदिकी व्यवस्था उक्ता। नाम अस्तिसिजो पृक्ते इत्यनेन यदुक्तं तद् छन्दसि बहुलं भवति इति तत्र उक्तम्। आह इति रूपं साधितम् आङ्पूर्वकात्। सर्वमाह इदम् आसीदिति प्राप्ते असधातोः आङ्पूर्वकात् आह इति रूपम्। अस्तेर्लङ् तिप् ईडभावः अपृक्तत्वात् धर्म्यालोपः ऋत्वविसर्गौ संहितायां तु भो भगो इति यत्त्वं लोपशाकल्यसिति यलोपः इति आह इत्यस्यैव रूपसिद्धिः तत्र उक्ता। ततः गोभिरक्षाः इति उदाहरणान्तरं तत्र पठितम्। क्षरधातोः इदम् अयं प्रयोगः पठितः। सिचः इडभावश्छान्दसः अडागमः शेषं पूर्ववत्। ततः ह्रस्वस्य गुणः जसि च इति पूर्वं पठितं सूत्रद्वयं तत्सम्बद्धं च वार्तिकमत्र पठितं। जसादिषु छन्दसि वावचनं प्राङ्णौ चङ्ग्युपधायाः। अस्य वार्तिकस्य अर्थः अस्माभिः चिन्तितः। अधा शतक्रत्वो यूयं शतक्रतवः विकल्पेन अत्र ह्रस्वस्य गुणः भवति इति भावः जसि परतः। पश्वे नृभ्यो यथा गवे पशवे, पश्वे पशवे उभयथापि भवति। ततः नाभ्यस्तस्याचीत् निषेधे बहुलं छन्दसि इति वक्तव्यम् इति वार्तिकं पठितं। नाम छन्दसि तु अयं निषेधः बहुलं प्रवर्तते इति। ततः नाम लघुपदगुणः बहुलतया प्रवर्तते इति। अनुषग्जुजोषत् अत्र लघुपदगुणेन स्थितमेव। ततः नित्यं छन्दसि इति पठितं। छन्दसि विषये चङ्ग्योपधाय रुवर्णस्य ऋत् नित्यं नित्यतया ऋदादेशः भवति इति। अवीवृधत् इति। ततः छन्दस्य पुत्रस्य इति अग्रिमं सूत्रं पठितं।
पुत्रभिन्नस्य अदन्तस्य क्यचि ईत्वदीर्घौ न मित्रयोः क्याच्छन्दसि इति युः मित्रयशब्दात् उ इति प्रत्ययः भवति इति भावः। अपुत्रस्य किं पुत्रीयन्तः सुदानवः अपुत्रादीनामिति वाच्यम् इति अग्रे वार्तिकं पठितं। जनीयन्तोऽन्वग्रवः जनमिच्छन्तः इत्यर्थः। तदनन्तरं सूत्रं पठितं दुरस्युर्द्रविणस्युर्वृषण्यति इति। एते क्यचि निपात्यन्ते भाषायां तु उप्रत्ययाभावात् दुष्टीयति द्रविणीयति वृषीयति रिष्टीयति इत्यादि निरूपाणि क्रमशः अत्र साधितानि। ततः सूत्रं पठितम् अश्वाघः स्यात्। अश्व अघ एतयोः क्यचि आत् स्यात् छन्दसि इति अर्थः दृष्टः। अश्वायन्तो मघवन् मात्वा वृका अघायवः न छन्दसि इति निषेधः। नेत्वमात्रस्य किन्तु दीर्घस्यापि इति अत्र इदमेव सूत्रं ज्ञापकं भवति। किम् अश्वाघः स्यात् इति तत्र ज्ञापकम् अपि अस्माभिः अत्र विचारितं। ततः सूत्रं पठितं देवसुम्नयोर्यजुषि काठके अनयोः क्यचि आत् स्यात् यजुषि कठशाखायां देवायन्तो यजमानाः सुम्नायन्तो हवामहे। इह यजुःशब्दो न मन्त्रमात्रपरः किन्तु वेदोपलक्षकः। तेन ऋगात्मकेऽपि मन्त्रे यजुर्वेदस्थे भवति किञ्च ऋग्वेदेऽपि भवति। स चेन्मन्त्रो यजुषि कठशाखायां दृष्टः। यजुषीति किं देवान् जिगाति सुम्नयुः। बहुवृचानामप्यस्ति कठशाखा ततो भवति प्रत्युदाहरणमिति हरदत्तः। ततः सूत्रं पठितं कव्यध्वरवृतनस्य रसिलोपः येषामन्त्यस्य लोपः स्यात् क्यचि ऋग्विषये सपूर्वया निविदा कव्यतायोः अध्वर्युं वा मधुपाणि दमयन्तं पृतन्युं कव्यत इति अपि च अध्वर्यु अपि च पृतन्यु इमानि उदाहरणानि अत्र साधितानि। ततः ददातेर्हि जहातेश्चक्ति इति पूर्वं पठितं। तत्र हि आदेशविधायकं सूत्रद्वयं तत् स्मृत्वा सूत्रं पठितमत्र विभाषा छन्दसि इति। छन्दसि तु हि इति आदेशः विकल्पेन भवति। हित्वा शरीरम् इति तत्र हि इति आदेशपक्षे नाम हा इति धातोः स्थाने हि इति आदेशपक्षे इदं तदभावपक्षे तु ईत्वं भवति। घुमास्तगापजहाति सांहलि इत्यनेन ईत्वे सति हीत्वा इति भवति इति। अत्र एतावत् पर्यन्तं वयं सूत्राणि पठितवन्तः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। देवान् जिगातीति नन्विदं प्रत्युदाहरणम् अङ्गद्वयविकलं यजुषि काठक इत्यंशद्वयस्यापि तत्राभावादित्याशङ्क्याः बहुवृचानामप्यस्तीति तत्रेदं दृष्टमिति भावः। काठक इति किं यजुर्वेदे शाखान्तरे मा भूत् अन्यत्र सुम्नयुरिदमस्ति। कवि अध्वरपृतना येषामन्त्यस्य लोपः स्यात् क्यचिपरे ऋचिविषये मृगयुवादिगणोध्वर्युशब्दः पठ्यते तद्व्युत्पत्त्यन्तरं बोध्यं। विभाषा जहातेरङ्गस्य विभाषा हि आदेशः स्यात् हीत्वेति हि आदेशाभावे घुमास्था इति त्वं क्वचित्तु हात्वेति पाठः तत्र छान्दसत्वात् घुमास्था इति त्वा भावः इति। एतावत् पर्यन्तं व्याख्याभागञ्च वयं गते पाठे पठितवन्तः। अयम् अस्माकं क्रमे वैदिकप्रक्रियायाः अस्याः तत्र चतुर्थः पाठः सप्तमस्य अध्यायस्य चतुर्थः पाठः सम्पन्नः गतपाठः। अधुना तावत् अस्माकं क्रमे वैदिक्याः प्रक्रियायाः सप्तमस्य अध्यायस्य पञ्चमः पाठः आरब्धः भवति। तत्र अग्रिमं सूत्रम् अधुना पठ्यते। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति वसुधितमिति। परन्तु सः मध्यभागात्
कथयन् अस्ति सूत्रं तु यद्यपि एवं भवति सुधितवसुधितनेमधितधिष्वधिषीय च इति तत्र आम् सुधितवसुधितनेमधित इति इमानि त्रीणि लुप्तप्रथमान्तानि पदानि वर्तन्ते। धिष्वधिषीय इति उभयद्वयं क्रियापदं वर्तते। च इति अव्ययपदं भवति। छन्दसि अङ्गस्य नच्छन्दस्य पुत्रस्य इत्यतः छन्दसि इत्यनुवर्तते। अङ्गस्य इति अधिकारः तु अत्र अस्ति एव। एवञ्च सूत्रार्थः द्रष्टव्यः। वस्तुतः सूत्रार्थः सरल एव। अत्र एते शब्दाः निपातिताः वर्तन्ते। नाम छन्दसि सुधितवसुधितनेमधितधिष्वधिषीय एतेषां शब्दानां निपातनं क्रियते। तत्र क्रमशः कस्मिन् शब्दे किं किं निपातितं वर्तते इति पश्यामः। प्रथमः शब्दः वर्तते सुधित इति। तत्र मूले किं कथयन् अस्ति इत्यपि पश्यामः। कथयति सुवसु नेम एतत् पूर्वस्य दधातेः क्तप्रत्यये इत्वन्निपात्यते एव। अत्र सुधितवसुधितनेमधित इत्यत्र धातुः समानः एव। कः? धा धातुः। परन्तु त्रिषु अपि स्थलेषु तत्र एकत्र सुपूर्वकः धा धातुः स्वीक्रियते, अपरत्र वसुपूर्वकः धा धातुः स्वीक्रियते, अपरत्र नेमपूर्वकः धा धातुः स्वीक्रियते। क्तप्रत्यये परतः इत्वन् निपात्यते। नाम अत्र इत्वन्न प्राप्नोति स्म, परन्तु इत्वस्य निपातनमत्र क्रियते। सम्यक्। उदाहरणानि कथयति। गर्भं माता सुधितं वक्षणासु इति अस्ति। सुधितम् इति प्रयोगः साध्यते। सुपूर्वकात् धा धातोः क्तप्रत्ययः। अयं धातुः अनिट् अस्ति। धत्तः इत्यादीनि रूपाणि भवन्ति खलु, दत्तः इत्यादिवत्। प्रकृतसूत्रद्वारा निपातनं क्रियते इटः। सम्यक्। ततः वस्तुतः आकारस्य स्थाने, परन्तु तथा न, मूले किमुक्तं? क्तप्रत्यये इत्वं निपात्यते। दधातेः क्तप्रत्यये दधातेः इत्वं भवति। नाम तत्र अलोन्त्यपरिभाषया धा इत्यत्र यः अन्त्यः आकारः वर्तते तस्य स्थाने इकारः भवति। अतः दध् इत दधित इति प्रयोगः तत्र सिद्धः भवति। नैव सुधित इति, क्षन्तव्यं, सुधित इति। ततः अग्रे कथयति वसुधितमग्नौ। तत्र व्याख्याता किं कथयति इति पश्यामः। सः कथयति कर्मधारय इति हरदत्तः। क्व वसुधित इति शब्दे कर्मधारयः वर्तते। हरदत्ताचार्यः पदमञ्जरी व्याख्याकारः कथयति वसूनां धातारं प्रदातारम् इत्यर्थः इति वेदभाष्यं। वेदभाष्ये क्वचित् एवम् उच्यते। वसूनां धाता यः वर्तते, धाता अर्थात् प्रदाता इति यः वर्तते, सः वसुधितः, तस्य द्वितीयाविभक्तेः एकवचने वसुधितम् इति भवति इति वेदभाष्ये क्वचित् पठितम् एतेन ग्रन्थकारेण। अतः तत्रत्यम् उद्धरणं ददाति। केन रचिते वेदभाष्ये इति तु न कथयति। भवतु। आम्, तर्हि वसु इति पूर्वकात् धा धातोः क्तप्रत्यये परतः इत्वं प्रकृतसूत्रेणैव अत्रापि निपात्यते। वसुधित इति भवति। नेमधितमिति व्याख्याता। मूले पश्यामश्चेत् नेमधिता न पौंस्या इति छान्दसमुदाहरणं तत्र प्रदत्तं वर्तते इति। ततः अत्रापि तथैव नेम इति पूर्वकात् धा धातोः क्तप्रत्यये परतः धा धातोः इत्वं निपात्यते। अतः नेम ध इत नेमधित इति सिद्धं भवति। ततः
व्याख्याता कथयति सामिपर्यायो नेमशब्दः अयं कर्मधारयः। समीचीनं भवतु। अग्रे किं कथयति? क्तिन्यपि दृश्यते, नाम क्तिनि प्रत्यये परतः अपि इदमित्वं दृश्यते। उदश्वेतं वसुधितिन्निरेके, तर्हि अत्रापि वसुपूर्वकात् धा धातोः क्तिनि इदमित्वं भवति। वसुधिति इति प्रयोगः सिद्धः भवति। द्वितीयाविभक्तेः एकवचने वसुधितिम् इति प्रयोगः सिद्धः भवति। ततः अग्रे धिष्व, अग्रिमशब्दः कः अस्ति सूत्रे? धिष्व। धिष्व वज्रं दक्षिण इन्द्रहस्ते। धत्स्व इति प्राप्ते व्याख्याता कथयति श्नाभ्यस्तयोरातः इत्याकारलोपः दधस्तथोश्च इति भष्भावः। सम्यक् स्पष्टं खलु? धा धातुः एव अत्र भवति। लोटि आत्मनेपदे मध्यमपुरुषस्य एकवचने थास् प्रत्ययः, थाससे इत्यनेन से इति भवति। शपः श्लू निपातनात् श्लौ इत्यनेन द्वित्वं, श्लौ इत्यनेन द्वित्वं यत् प्राप्तं भवति तन्न भवति। आकारस्य इत्वं भवति। सवाभ्यां वामौ एतेन वत्वं भवति। धिस् व षत्वं भवति। धिष् व धिष्व। लोके तु द्वित्वादिकार्यं कृत्वा धत्स्व इति भवति इति स्पष्टतया भेदः दर्शितः एव। अतः इत्व निपातनकारणात् एवं क्रियापदे अपि व्यत्यासः भवति इति। सम्यक्। ततः धत्स्वेति प्राप्ते अस्तु। सुरेता रेतो धिषीय इति अन्तिमशब्दः यः सूत्रे दृश्यते। किं कथयति? आशीर्लिङ् इट् इटोत् धिसीय इति प्राप्ते इति कथयति। व्याख्याता कथयति आशीर्लिङ्गात्मने पदोत्तमपुरुषैकवचने दधातेरित्वं निपात्यते तदाह आशीर्लिङ् इति। एवं खलु? अतः अन्यथा धासीय इति भवेत् लोके इति भेदः प्रकृते वर्तते। समीचीनम्। अग्रे पूर्वं पठितं सूत्रमेकं स्मारयन् अस्ति। हलन्तप्रकरणे तत् सूत्रं पठितं स्त्रीलिङ्गे प्रायः। अपोभि, एवं खलु? अद्भिः अद्भ्यः अद्भ्यः इमानि रूपाणि भवन्ति न वा? अतः प्रकृते तादृशी व्यवस्था वेदे काचित् विशेषेण उच्यमाना वर्तते। तत्र वार्तिकमग्रे अस्ति। मासश्छन्दसीति वक्तव्यम् इति। तत्र वेदे मासशब्दस्य सकारस्य तकारादेशः भवति। क्व वेदे एव खलु? भादौ प्रत्यये परतः भि इत्युक्तं खलु? अपोभि, तस्य सम्बन्धः प्रकृते वर्तते। तर्हि प्रयोगः साध्यते माद्भिः। प्रकृते मासशब्दात् भिस् इति प्रत्ययः भवति। पद्दन्नो मासृन्निषसन् कथयति खलु व्याख्याता? पश्यन्तु, पद्दन्नो मास् इति मासशब्दस्य मास् आदेशः। पद्दन्नो मासृन्निषसन्नियुषन्दोषण्य किञ्चकन्नुदन्नासञ्छस् प्रभृतिषु खलु? मास् इति आदेशः। मास् भि, तदनन्तरं प्रकृतसूत्रेण तत्त्वम् अर्थात् तकारः मात् भि जष्टुं माद् भि इति प्रयोगः सिद्धः भवति। सम्यक्। शरद्भिः इत्यस्ति अग्रिमः प्रयोगः। अत्र मासश्छन्दसीति वक्तव्यम् इत्युक्तं खलु? तर्हि शरद्भिः इति कथनस्य प्रयोजनं किम्? एतत् पृथक् नास्ति। अतः मध्ये पूर्णविरामः यः स्थापितः अभूत्, माद्भिः पूर्णविरामः शरद्भिः, मम पुस्तके, भवतां पुस्तके कदाचित् नास्ति यदि तर्हि सम्यक्, सः पूर्णविरामः अपसारणीयः, सः नापेक्षितः। माद्भिः शरद्भिः इत्येव वक्तव्यम्। समीचीनम्।
ततः प्रकृते इतोपि वार्तिकमेकं वर्तते, तद् पश्यामः। किमस्ति? स्वतवसो रुषसश्चेष्यते। स्ववस् स्वतवस् उषस् समाहारद्वन्द्वः एतेषां वर्तते खलु। एतेषां शब्दानामपि तकारान्तादेशः वेदे भकारादौ विभक्तौ परतः अपेक्षितः इष्यते इत्युच्यते। सम्यक्। तर्हि स्वस् भिस् एतेन दकारादेशः वार्तिकेन स्वद्भिः इति प्रयोगः सिद्धः भवति खलु। स्वद्भिः इत्युक्तं खलु। अवतेरसुन् शोभनम् अवह येषां ते स्ववसः तैः। एतद् स्वद्भिः इत्यस्य विग्रहः उक्तः। अवतेः असुन् नाम औणादिकः अयमसुन् पूर्वं पठितः वर्तते। सु इत्यनेन सह समासः भवति। शोभनार्थे सु इति प्रयुज्यते। एवं खलु। तु इति सौत्रः धातुः तस्माद् असुन् खलु। एतदधुना स्वतवस् एतस्य कृते वदन्नस्ति वा इति पश्यामः। स्वन्तवो येषां तैः स्वतवद्भिः एवमेव। तवस् इति शब्दः अत्र साध्यते तु धातोः सौत्रः अयं। स्वत्वद्भिः नाम स्वतवस् इति शब्दः भवति। तस्य सकारस्य भकारादौ विभक्तौ परतः तत्र तकारः भवति, जष्ट्वेन दकारः भवति। स्वतवद्भिः इति प्रयोगः सिद्धः भवति। समुषद्भिः अजायथाः इति। एवं खलु। कः अन्तिमः शब्दः? उषस् इति। प्रकृते तदेव समुषद्भिः समपूर्वकात् उषस् इति शब्दः सकारान्त तस्य भादौ विभक्तौ परतः दकारान्तादेशः उषद्भिः इति रूपं सिद्धं भवति। इदम् अग्रे कथयति। मिथुने असिः वसेः किच्चेत्यसि प्रत्ययेति हरदत्तः नाम उषस् शब्दविषये हरदत्तः एवं कथयति खलु। नाम वस् इति धातोः असि इति प्रत्ययः अत्र अस् इति अवशिष्यते। स च कित् भवति। कित्वात् वसधातोः सम्प्रसारणं भवति। षत्वादिकं कृत्वा उषस् इति शब्दः सिद्धः भवति। हरदत्ताचार्यः इत्थं कथयति। परन्तु पञ्चपादिरीत्या उणादिपाठः द्वेधा लभ्यते। पञ्चपादी उणादिपाठः, दशपादी उणादिपाठः इत्येवं द्वेधा लभ्यते। अतः पञ्चपादीरीत्या तु तत्र उषः कित् नाम एतत् सूत्रमेव पूर्वमस्ति। उषः कित् नाम उषधातोः सुन् प्रत्ययः भवति। स च कित् इति भवति खलु। उषदाहे इति धातोः असि प्रत्यये परतः उषस् इति रूपं सिद्धं भवति। किदिति प्राग्व्याख्यातं नाम पूर्वम् अस्माभिः तस्य व्याख्या कृता वर्तते एव इति भावः। इदानीं पूर्वं तिङन्तेषु पठितं सूत्रम् अस्माभिः अत्र स्मर्तव्यं। कृषेश्छन्दिति इति सूत्रस्य पठनाय। अतः तत् सूत्रमत्र कथयति मध्ये किं न कवतेर्यङि। कोऽर्थः? कवतेः अभ्यासस्य च्युत्वं न स्याद् यङि को कूयते इति साध्यते। अन्यथा अभ्यासच्युत्वं प्राप्तं भवति स्म अभ्यासे चर्चा इत्यनेन। व्याख्याता कथयति न कवतेरिति अनुवृत्त्यर्थ उपन्यासः नाम अयम् उपन्यासः अनुवृत्त्यर्थः कृतः वर्तते। सूत्रस्य अत्र पाठः अनुवृत्तेः ज्ञापनाय कृतः वर्तते इति भावः। तर्हि किं सूत्रं? कृषेश्छन्दसि इति भवति अग्रिमं सूत्रम्। तत्र कृषेः इति षष्ठीविभक्तेः एकवचनान्तं भवति। छन्दसि इति सप्तम्यन्तं भवति। न कवतेर्यङि इत्यतः न ञङि इत्यनुवर्तते। गुहोश्चुः इत्यतः च्युः इत्यनुवर्तते। अत्र लोपोऽभ्यासस्य इत्यतः अभ्यासस्य
इति च अनुवर्तते। सम्यक्। आम्, कः अर्थः? व्याख्याता कथयति यङि अभ्यासस्य च्युत्वं न, यङि परतः अभ्यासस्य च्युत्वं कृषधातोः अपि न भवति इत्युच्यते। कः प्रयोगः? करीकृष्यते। व्याख्याता कथयति ऋग्रिकौच् ऋगिति रीगागमः लोके तु चरीकृष्यते कृषीलवः, चरीकृष्यते इति भवति, नाम अभ्यासच्युत्वं भवत्येव, प्रक्रिया ज्ञायते एव खलु। कृषधातोः तत्र धातोरेकाचोहलादेः क्रियासमव्यवहारे यङ् इत्यनेन यङ् इति प्रत्ययः भवति। स्नाद्यन्ताधातु इत्यनेन धातुसंज्ञा, संयमः इति द्वित्वं हलादिकार्यम् उरत् अपरत्वम् इत्यादिकं कृत्वा क कृष य इति भवति। कोः चोः इत्यनेन च्युत्वं प्राप्तं भवति, परन्तु कृषेश्छन्दति इति प्रकृतसूत्रेण पठ्यमानेन च्युत्वनिषेधः क्रियते। ऋग्रुकौच् लुग् इत्यनेन रीगागमः भवति। करीकृष्य इति प्रयोगः। करीकृष्यते, करीकृष्यति ञङन्तः धातुः भवति, ततः प्रत्ययोत्पत्तिं विधाय करीकृष्यते इति प्रयोगः तत्र सिद्धः भवति इत्यस्ति विशेषः। अग्रिमं सूत्रम् अधुना वयं पठामः। सुदीर्घं सूत्रं वर्तते। अत्रापि शब्दाः बहवः निपातिताः वर्तन्ते, परन्तु कस्मिन् किं किं निपातितमस्ति इति वयम् इदानीं पठिष्यामः अवधानेन। अहमेकवारं समग्रं सूत्रं पठामि। दादर्ति दर्धर्ति दर्धर्षि बो भूतु ते तिक्ते लर्ष्यापनि फणत् संसनि शदत्करी कृत्कनि क्रदद्भरी भ्रद्दविध्वतो दविद्युतत्तरित्रतः सरि सृपतं वरि मृजन् मरि मृज्या गनी गनी गन्तीति च इत्येवम् इदं सूत्रं भवति सुदीर्घम्। अत्र पश्यामः कथं पदच्छेदः। दाधर्ति दर्धर्ति धर्धर्षि बो भूतु ते तिक्ते अलर्षि आपनि भणत् संसनि ष्यदत् करीकृत् कनिकृदत् भरिभ्रत् दविध्वतः दविद्युतत् तरित्रतः सरिसृपतं वरिवृजत् मर्मृज्य आगनीगन्ति एवं खलु। इमानि अत्र पृथक् पृथक् पदानि एव बोध्यानि। एतानि निपात्यन्ते, कथयति खलु मूले, एते 18 निपात्यन्ते, कति सन्ति? 18 वर्तन्ते इमे। अतः क्रमशः कस्मिन् कस्मिन् किं किम् अत्र निपात्यते इति पठन्तः अग्रे गच्छामः। वैदिकानि चात्रोक्तानि उदाहरणानि तानि अपि मूले पश्यन्तः गच्छामः। व्याख्याता कथयति धृङ इति मूलं पश्यामश्चेत् आद्यास्त्रयो धृङो धारयतेर्वा, धृङ अवस्थाने धारयतेर्वा वेति स एव ण्यन्तः। तत्र दाधर्तीत्यत्र धारयतेः शपः श्लौ णिलुक् अभ्यासस्य दीर्घञ्च निपात्यते खलु। तर्हि कः प्रथमशब्दः कः वर्तते? दाधर्ति। किं कथयति व्याख्या? किं किं निपात्यते? दाधर्ति इत्यत्र धारयतेः शपः श्लौ णिलुक् अभ्यासस्य दीर्घत्वं च निपात्यते। अग्रे किं कथयति? ध्रियः वा शे प्राप्ते। ध्रि धातोः अपि शुद्धात् इदं भवत्येव खलु। शे प्राप्ते व्यत्ययेन शप्, तत्र श्लौ अभ्यासस्य दीर्घत्वं च कथयति। अत्र परस्मैपदमपि निपात्य तस्यैव यङ् लुक्यभ्यासस्य ऋगाद्यपवादकं दीर्घत्वं निपात्यते इति। एतावत् पर्यन्तमत्र निपातितं वर्तते न वा? अतः ण्यन्तात् धारयतेः अपि अयं शब्दः दाधर्ति इति निपात्यते, ण्यन्तभिन्नादपि अयं शब्दः दाधर्ति इति प्रकृते निपात्यते इति भावः। आद्यास्त्रयः धृङः धारयतेर्वा इत्युक्तं। तर्हि के ते? दाधर्ति दर्धर्ति
दर्धर्षि एवं खलु दर्धर्ति इत्यत्र तु अग्रे वदिष्यति एव। तत्र मूले उदाहरणमपि कथयिष्यति वा इति न सूत्रे विद्यमानशब्दः एव अत्र ग्राह्यः अस्माभिः। एवं किल स्पष्टं खलु। धृधातोः लट् तिपि शपि शपं प्रबाध्ये श्लौ इत्यनेन द्वित्वं धृधृ तिप् धृधृति उरुत् धरधृति रप्रत्ययम् हलादिशेषः दधृति अभ्यासस्य दीर्घः दाधृति धृ इति ऋवर्णस्य गुणः दाधर्ति इति भवति। एवं खलु इति। ततः यङ्लुकः पक्षे अपि इदं भवत्येव। व्याख्यातरद्वित्राः पङ्क्तयः याः उक्ताः ताः पुनः पश्यामः। तत्र दाधर्ति तत्र धारयतेः शपः ष्णौ श्लौ णिलुक् अभ्यासस्य दीर्घत्वं च निपात्यते। धृङो वा शेवा व्यत्येन शप इति श्लौ अभ्यासस्य दीर्घत्वं च अत्र परस्मैपदमपि निपात्य तस्यैव यङ्लुकि अभ्यासस्य ऋगाद्यपवादकं दीर्घत्वं च निपात्यते। यङ्लुगन्तादपि अयं प्रयोगः साध्यते, ण्यन्तादपि अयं प्रयोगः सिद्ध्यति, शुद्धाद्धृधातोः अपि अयं प्रयोगः दाधर्ति इति सिद्ध्यति इति अत्र भेदः अवगन्तव्यः। सम्यक्। इदानीम् आम् यत्र णिच् भवति तत्र णिलुक् कर्तव्यः प्रयोगः तथैव सिद्धः भविष्यति। यङ्लुकि तु तत्र धृधातुः आदौ यङ् भविष्यति, यङो चेत्यनेन यङ्लुक् भविष्यति, संयङो इत्यनेन द्वित्वम् अन्यत् अभ्यासादिकार्यं सर्वं ऋतश्च इत्यनेन ऋगागमः प्राप्तः भवति, ऋगागमश्च, परन्तु दीर्घनिपातनम् अत्र निपातनवशादेव अवगन्तव्यः। अतः यङ्लुकि अपि वेदे अयं प्रयोगः दाधर्ति इति अवगन्तव्यः। ण्यन्तः अपि दाधर्ति इत्येव प्रयोगः, शुद्धाद्धृधातुः अपि दाधर्ति इति प्रयोगः वर्तते। आं वेदे तत्र तत्र कः प्रसङ्गः तत्र अस्ति, तत्र यङ्लुगर्थः यङ्लुगन्तार्थः अपेक्षितः वा, ण्यन्तार्थः अपेक्षितः वा, अथवा शुद्धधातोः अर्थः अपेक्षितः वा इति तत्र प्रसङ्गानुरोधेन अस्माभिः निर्णयः कर्तुं शक्यते। समीचीनम्। ततः मूले तर्हि दाधर्ति इत्येतस्मिन् विषये एषा चर्चा कृता। दर्धर्ति इत्यत्र किम् अस्ति, व्याख्याता किं कथयति पश्यन्तु। दर्धर्ति इत्यत्र यङ्लुक् पक्षे दाधर्तीति निपातनेन प्राप्तस्य दीर्घस्य अभावः निपात्यते। एवं खलु, नाम सर्वापि रूपसिद्धिः दाधर्ति इत्येवदेव, परन्तु दीर्घस्य अभावः निपात्यते तावदेव। दर्धर्ति इति अपि भवति, धातुः सः एव। त्रिधा च रूपाणि यङ्लुकि ण्यन्तात् शुद्धाच्च, यङ्लुगन्तात् ण्यन्तात् शुद्धाच्च धातुः। अग्रे कथयति ऋग्रिकौ च लुकि ऋतश्च इत्येव ऋक्सिद्धः। क्व दर्धर्ति इत्यत्र श्लुपक्षे तु ऋगपि निपात्यः, श्लुपक्षे तु ऋगः अपि निपातनं कर्तव्यम् इति दर्धर्ति इति द्वितीयशब्दे किं किं निपात्यते तद्विषये उक्तम्। अग्रे कथयति दर्धर्षि, तृतीयः शब्दः धृधातोः यः साध्यते। दर्धर्षि इत्यत्र यङ्लुक् पक्षे न किञ्चिन् निपातनं, किन्तु श्लावेव, श्लौ परत एव निपातनं भवति। यङ्लुगन्तपक्षे तु दर्धर्षि इति स्वतः एव सिद्ध्यति इति भावः। एवं खलु इति अत्र कश्चन विशेषः उक्तः। आम्, अग्रिमः प्रयोगः बोभूतु इति साधनीयः वर्तते। तत्र यङ्लुक् भाषायामपि भवति इति प्रयोगस्य ज्ञापनाय दाधर्ति दर्धर्षि इत्यादि सूत्रम् अस्माभिः पूर्वं स्मृतम् आसीत्, भवन्तः स्मरेयुः। तत्र यङ्लुक् भाषायामपि भवति इति यङ्लुगन्तप्रकरणे अयं विचारः प्रवृत्तः आसीत्, भवन्तः स्मरेयुः। तत्र दाधर्ति दर्धर्षि इति सूत्रे बोभूतु इति ज्ञापकं स्वीक्रियते स्म, परन्तु सूत्रमधुना पठ्यमानं वर्तते, तस्य तदीयञ्च उदाहरणमपि अधुना अत्र अस्माभिः विचार्यमाणं वर्तते। सम्यक्, अस्तु। किं कथयति अग्रे इति चेत्
भवतेर्यङ्लुवन्ताल् लोट् गुणाभावः इति मूलेपि उक्तं खलु भवतेर्यङ्लुवन्तस्य गुणाभावः तेन भाषायां गुणो लभ्यते भाषायां तु गुणः भवत्येव अपि च भाषायाम् अयं प्रयोगः भवत्येव इति अन्यथा बोभूतु इति स्यात् लोके तु बोभूतु इत्येव परन्तु प्रकृते तु बोभूतु इति गुणाभावः निपात्यते द्वित्वादिकं सर्वं यङ्लुवन्तात् पूर्वदेव ज्ञेयं विचारः अयं यङ्लुवन्तप्रकरणे कृतः वर्तते अतः तथा विस्तरेण न कथयन् अस्ति व्याख्याता कथयति ननु भूसुवोऽस्ति इत्येव गुणनिषेधे सिद्धे निपातनमनर्थकम् इति चेत् सत्यं ज्ञापकार्थं तर्हि निपातनम् एतद् ज्ञापयति अन्यत्र यङ्लुवन्तस्य गुणप्रतिषेधो न भवतीति तेन बो भवीति इति भाषायां गुणसिद्धः अयं सर्वविचारः पूर्वं कृतः अस्ति अस्माभिः यद्यपि तत्र विचारप्राधान्यम् अस्य विषयस्य आसीत् यत् भाषा यङ्लुवन्तः प्रयोगः भाषायामपि भवति वैदिक एव अयं प्रयोगः इति वदन्तः परास्ताः भवन्ति एवं सिद्धान्तेन इति भावः सम्यक् इत्यस्ति विशेषः तदेतदाह तेन भाषायाम् इति गुणो लभ्यते भाषायां गुणो लभ्यते तेन भाषायां गुणो लभ्यते नाम वो भवतु इति भवति अस्तु मूले तदुक्तम् अग्रे तृतीयशब्दः कः वर्तते बो भूतु दाधर्ति दर्धर्ति धर्धर्षि बो भूतु ते तिक्ते इत्यस्ति तत्र कथयति किं मूलं द्रष्टव्यं तिजेर्यङ्लुमन्तात् तङ् एवं खलु क्व कस्य ते तिक्ते इति वस्तुतः यङ्लुवन्तात् सर्वदापि आत्मनेपद परस्मैपदप्रत्ययः एव भवति वा न वा परन्तु तङ् अत्र निपात्यते व्याख्याता कथयति तिजेर्यङ्लुङ्ग्यात्मनेपदं निपात्यते अन्यथा अस्माभिः पूर्वं पठितमेव अस्ति सर्वदा परस्मैपदमेव यङ्लुवन्तात् भवति इति सिद्धान्तः अस्माभिः पूर्वं सूक्ष्मतया ज्ञात एव अस्ति तदाह तिजेरिति मूले व्याख्यायां ऋगतौ लटि सिपि श्लौ इति द्वित्वम् अभ्यासस्य हलादिशेषापवादः रेफस्य लत्वं निपात्यते कस्मिन् विषये इदमुच्यते ऋगतौ नैव ऋगतौ इति तु भिन्नः एव विचारः अग्रे आरब्धः वर्तते तिजेरिति ते तिक्ते इति एतावत् पर्यन्तं तु विचारः सम्पन्नः वर्तते एव चोहुकु इत्यनेन कुत्वं चापि न विस्मर्तव्यं ते तिज् ता इत्यवस्थायां ते तिक् कुत्वं कुत्वानन्तरं चर्त्वं ते तिक् त एत्वं ते तिक्ते इति अवश्यं स्मर्तव्यम् आम् ते तिक्ते अलर्षि इत्यस्य अग्रिमः प्रयोगः तद्विषये उच्यते किमुच्यते ऋगतौ लटि सिपि श्लौ इति द्वित्वं ऋ सि अभ्यासस्य हलादिशेषापवादः रेफस्य लत्वं निपात्यते वा न वा ऋ सि इति जायते खलु उरदत्वं भवति अरृ सि ततः किमुक्तम् अभ्यासस्य हलादिशेषापवादः रेफस्य लत्वम् अल् ऋ षि ततः ऋ इत्यस्य गुणः अल् अर् षि अलर्षि षत्वं च भवति अलर्षि इति व्याख्याता कथयति अर्तिविपर्त्योश्च इत्यभ्यासस्य प्राप्तस्य इत्वस्य अभावः निपात्यते क्व अलर्षि इत्यत्र एव तदाह इयर्तेति मूले पश्यन्तु इयर्तेः लटि हलादिशेषापवादः रेफस्य लत्वम् इत्वाभावश्च निपात्यते अलर्षि युग्म खजकृत् पुरन्दरा इति तत्र उदाह्रियते व्याख्याता कथयति इयर्तेरिति करोतेर्यङ्लुमन्तस्य शत्रुभ्यासस्य चुत्वाभावः निपात्यते एतत् प्रायः अग्रिमशब्दस्य विषये उच्यते वा इति अलर्षि नैव अत्रैव उच्यमानं वर्तते वा तदाह करोतेरिति चुत्वाभाव इति
करोति इति विचारः तु व्याख्यात्र बहु अग्रे आरब्धः वर्तते। करिकृत् कनिकृत् प्रायः तत्र स्यात् पश्यामः। ततः पूर्वं मूले यः विचारः अस्ति तं पश्यामः। किं कथयति मूले द्रष्टव्यम्। अलर्षि इति प्रयोगः साधितः खलु सम्यक्तया। अधुना अग्रे पश्यन्तु। तत्र कथयति सिपानिर्देशः न तन्त्रम्। अलर्षि इति मध्यमपुरुषस्य एकवचने सिपा खलु निर्देशः कृतः वर्तते, तस्य मुख्यता नास्ति इति। अतः अलर्ति दक्ष उत इति प्रथमपुरुषस्य एकवचने अपि प्रयोगाः दृश्यन्ते। निपातनं तु यथा यथम् अलर्षि इति इत्यत्र यथा तद्वत् तत्रापि अवगन्तुं शक्यते। एवं खलु। अग्रे शब्दः दृश्यते आपनीफणत् इति। तद्विषये कथयति मूले किं फणतेराङ् पूर्वस्य यङ्लुङन्तस्य शतरी अभ्यासस्य नीगागमः निपात्यते अन्वा पनीफणत् इति। नाम फणतेः आङ् पूर्वकात् फणधातोः यङ्लुङन्तः भवति। यङ्लुङन्ते परतः तत्र धातुः द्वित्वादिकं भवति। आ फण अत् आ फण अत् अभ्यासकार्यम् आ पफण अत् आ पनीफणत् नीगागमः अभ्यासस्य आपनीफणत् अन्वापनीफणत् शत्रुप्रत्ययान्तः अयं प्रयोगः भवति नपुंसकलिङ्गे प्रथमपुरुषस्य एकवचने अथवा वेदे यथा तत्र संगतिः भवति सा प्रथमा वा द्वितीया वा अत्र गृहीतुं शक्या। जगत् इति शब्दवत् रूपाणि आपनीफणत् आपनीफणति आपनीफणन्ति इत्यादीनि रूपाणि अवगन्तव्यानि। ततः सन्सनिष्यदत् इति अस्ति अग्रिमः शब्दः। अत्र किं निपात्यते इति कथयति व्याख्याता। किं स्यन्देः सम्पूर्वस्य नाम सम इति उपसर्गपूर्वकस्य स्यन्देः मूलं द्रष्टव्यं, व्याख्यायां नास्ति। यङ्लुकि शतरि नाम यङ्लुकि यङ्लुङन्तात् शत्रुप्रत्ययः अभ्यासस्य निक् नाम निगागमः निपात्यते धातुसकारस्य षत्वं धातोः सकारः यः वर्तते तस्य षत्वं च भवति। सम्पूर्वात् स्यन्दूप्रस्रवणे इति भवति। सं स्यन्द् धातोः द्वित्वम् अभ्यासकार्यं सं स स्यन्द् एतेन निगागमः सं सनि स्यन्द् षत्वं शत्रुप्रत्ययः सन्सनि ष्यत् प्रयोगः कः सन्सनि ष्यदत् इति। सन्सनि ष्यद् अत् शत्रुप्रत्ययः इति भावः। सन्सनि ष्यदत् अनितनाम हलोपधायाक् इत्यनेन धातोः नकारस्य लोपः अपि अवधेयः सम्यक् इति अस्ति अत्र कश्चन विशेषः। ततः अग्रे शब्दः भवति यः साधनीयः वर्तते करिकृत् इति। तत्र किं निपात्यते इति कथयति मूले करोतेर्यङ्लुङन्तस्य अभ्यासस्य चुत्वा भावः। कृधातोः यङ्लुङन्तस्य अभ्यासस्य चुत्वा भावः भवति। एवं खलु। तर्हि चुत्वा भावः एतदनन्तरं वस्तुतः पूर्णविरामः स्थापनीयः। अत्र कनिक्रदत् उदाहरणं तु योगदग्रे दास्यति। करिकृत् क्षन्तव्यः। उदाहरणमत्र लेखनीं वस्तुतः वा न वा। करिकृत् इति उदाहरणं मम पुस्तके न दृश्यते, अतः भवतां पुस्तके यदि अस्ति करिकृत् इति तर्हि वरम्, अन्यथा तत्र लेखनीं। यदि मोतिलाल् बनारसीदास् प्रकाशनमस्ति तर्हि तु लेखनीं भवेत्। अस्तु। आम्, तर्हि चुत्वा भावः, अन्यथा चरिकृत् इति भवति खलु इति क्लेशः जायते। कृधातोः यङ् भवति, संज्ञकोः द्वित्वम् अभ्यासकार्यम् उरदत्वं कृ अत् ऋतश्च इत्यनेन ऋगागमः करिकृ अत्
एवं खलु यण करि कृत् इति अत्र विशेषः भवति। शत्रुप्रत्ययः अत्रापि अवगन्तव्यः भवति। शत्रन्तः एव अयमपि प्रयोगः करि कृत् इति सिद्ध्यति। तत्र अस्मिन् विषये व्याख्यात्रा उक्तं खलु। ततः पूर्वं किमुक्तवान् व्याख्याता अर्तिविपर्तयोश्चैत्यभ्यासस्य प्राप्तस्य इत्वस्य अभावः निपात्यते। तत्पूर्वं प्राक्तनप्रयोगस्य तेतिक्ते इत्यत्र प्रायः नैव अलर्षि इत्येतस्य विषये प्रायः अस्तु। वयं तु अग्रे आगतः। तदाह ईर्यतेरिति अस्तु। करोतेर्यङ्लुङन्तस्य क्षत्रियभ्यासस्य चुत्वाभावः निपात्यते इति करिकृत् इति विषये उक्तं। ऋतश्च इति ऋगागमः इत्यपि करिकृतविषये इति उक्तं। तदाह करोतेरिति तच्च मूले उक्तम् अस्माभिः पठितं च। चुत्वाभावः इति कोहोश्चु इति प्राप्तस्य चुत्वाभावः प्राप्तस्य तदनन्तरं पूर्णविरामः स्थापनीयः। अस्तु। तदनन्तरं अग्रे प्रयोगः यः शब्दः निपातितः वर्तते सूत्रे सः कः कनिक्रदत्। तत्र किं किं निपातितं तत्र मूले अवलोक्यतां। व्याख्यात्रा तत्र किमपि नोक्तमस्ति। क्रन्देर्लुङि क्रन्दलुङ् च्लेः अङ् दुर्वचनम् अभ्यासस्य चुत्वाभावः निगागमः च नाम एते अत्र निपात्यन्ते इति भावः। कनिक्रदज्जनुषम् अक्रन्दीत् इत्यर्थः। सम्यक् समीचीनं। तर्हि निपातनमत्र किमिति अवगतं खलु। क्रदि आह्वाने रोदने च इति त्वान्नं भवति। लुङ् चिलीति विकरणप्रत्ययः तस्य अङ् द्वित्वं तिप् इति तु भवति एव तस्य तु इति अवशिष्यते। अभ्यासस्य चुत्वाभावः निगागमः च निपात्यते एवं खलु। अतः क कृन्द् त इतश्च इत्यादिकं सर्वं कृत्वा ततः अभ्यासस्य निगागमः कनि क्रन्द अत अनितां हलुक्तः इत्यनेन नकारस्य लोपः कनि क्रदत्। स्वां सुलुक् इत्यादिना नैव एतत्तु तत्र क्रियापदं भवति खलु कनि क्रदत् इति। अस्तु। च्लेरङ् इत्युक्तं खलु साक्षात्। तर्हि कनिक्रदज्जनुषम् इति चेत् नाम यदि लुङः अयं विषयः तर्हि तु अत्र अडागमः भावः छान्दसः वा इति वक्तव्यम् इति द्रष्टव्यम्। अस्तु। अर्थः तु स्फुटतया उक्तः एव मूले अक्रन्दीत् इति। सम्यक् भवतु नाम अग्रिमशब्दः भवति बरिभ्रत् न वा। इदं साधने तत्र व्याख्याता कथयति पश्यन्तु। बिभर्तेर्यङ्लुङन्तस्य शतरि नाम भृ इति धातुः भवति। यङ्लुङन्तस्य शत्रुप्रत्ययः भवति वा न वा। ततश्च अभ्यासस्य जष्ट्वाभावः निपात्यते। यः अभ्यासः वर्तते तस्य जष्ट्वन्न भवति इति। अतः अन्यथा बरिभ्रत् इति भवति स्म। एवं च भरिभ्रत् इत्येव भवति इति भावः। तदाह बिभर्तेरिति मूले पश्यन्तु। बिभर्तेरभ्यासस्य जष्ट्वाभावः वियो भरिभ्रत् ओषधीषु इति। जष्ट्वाभावः अभ्यासे चरति प्राप्तस्य इति कथयति। भृधातोः द्वित्वम् अभ्यासस्य जत्वस्य जष्ट्वाभावः निपात्यते। भृ यङ् धा तत्र यङ्लुङन्त यङ् लुक् भवति। भृ इति अवशिष्यते। द्वित्वम् उरुदत्वं रपरत्वं हरादिशेषः बभृ इति जायते। अभ्यासे चर्चित्यनेन जष्ट्वं प्राप्तं भवति। प्रकृतसूत्रेण निषेध्यते। ऋतश्चेत्यनेन ऋगागमः बरिभृ इति भवति। ततः शत्रुप्रत्यये याणादिकं कृत्वा बरिभ्रत् क्षन्तव्यं भरिभ्रत् इति सिद्धं भवति। अग्रिमशब्दः भवति
दविध्वतः दविध्वतः यः सूत्रे पठितः वर्तते तत्र किं किं निपात्यते इति पश्यामः। व्याख्याता कथयति दविध्वत इति, परन्तु मूले पश्यन्तु यद्यद् निपातितं तत् सर्वं मूले उक्तं वर्तते। किं ध्वरतेर्यङ् लुगन्तस्य शतरी अभ्यासस्य विगागमः, एवं खलु। नाम प्रकृतधातुः कः, ध्रु ऊर्ध्वने शत्रन्तम् इदं भवति। अभ्यासस्य विगागमः, कः आगमः, विगागमः। एतत् प्रयोगः कः अस्ति, धवित्वता इति, धवित्तत् इति। विगागमः धातोः ऋकारलोपश्च, दविध्वता। दविध्वतोरश्मयः सूर्यस्य, व्याख्याता कथयति ध्वरतेर्यङ्लुगन्तस्य शत्रुरूपम् अनाभ्यस्ताच्छतुः इति नुं प्रतिषेधः, एवं खलु। इति विशेषः भवति। अभ्यासकार्याणि सर्वाणि तानि सर्वाणि पूर्वदेव भवन्तः जानन्ति एव। ततः अग्रिमः शब्दः यः साधनीयः अस्माभिः सः भवति दविद्युत्तत् सूत्रे यद् अस्ति तत्र व्याख्याता कथयति द्युतेर्यङ् लुगन्तस्य शतरि अभ्यासस्य सम्प्रसारणभावः अत्पञ्च निपात्यते। द्युतधातुः वर्तते, तद् मूलेपि उक्तं द्युतेरभ्यासस्य सम्प्रसारणाभावः अत्वं विगागमश्च, नाम एतत् सर्वमपि निपात्यते। व्याख्याता कथयति, मूले कथयति उदाहरणं, नाम मन्त्रांशं कथयति। किं कथयति, द्युतदीप्तौ, पुनः पुनः अतिशयेन द्योतते, यङ् भवति, यङ् लुगन्तः धातुः भवति, ततः तद्वित्वादिकम् अभ्यासकार्यादिकं द्युतिस्वाप्योः सम्प्रसारणम् इति सम्प्रसारणं च प्राप्तं भवति, तस्यापि अभावः अत्र निपात्यते। तदेव उक्तं खलु, सम्प्रसारणाभावः अत्वं विगागमः, अत्वमपि च विक् इत्यस्य आगमः, द्युत अत् विक्, अभ्यासस्य अत्वं च दविद्युतत् इति प्रकृते सिद्धं भवति रूपम्। तदाह द्युतेरिति तद्मूले उक्तमेव अस्ति खलु। द्युते किमुक्तं, पङ्क्तिः पठिता एव, पुनः पठामि। द्युतेरभ्यासस्य सम्प्रसारणाभावोक्तं विगागमश्च। अस्तु, अग्रिमः शब्दः भवति यः निपात्यते तरित्रतः इत्यस्ति। तरित्रतः, तत्र किं किं निपात्यते इति पश्यामः। ततः पूर्वं व्याख्याता इतोपि कथयति, किं सम्प्रसारणाभावः इति द्विस्वाप्यः सम्प्रसारणम् इति प्राप्तस्य। अस्तु, भवतु नाम। ततः अग्रे एतत् सूत्रविषये किमपि न कथयन्नस्ति, तद् अग्रिम तत्र उदाहरणत्वेन अग्रे कथयिष्यति। भवतु नाम। तत्र कथयति सहोर्जा तरित्रतः, परन्तु ततः पूर्वं कथयति तरतः शतरि श्लौ अभ्यासस्य ऋगागमः। तरतः इति नास्ति, तत्र मम अत्र एकारस्य मात्रा लुप्ता वर्तते, तरतेः इति अस्ति। अतः तत् सम्यक् कर्तव्यं। तरते नाम तृप्लवनसन्तरणं, शतरि नाम शत्रुप्रत्यये परतः श्लौ अभ्यासस्य ऋगागमश्च भवति। तरित्रतः न वा, तत्र श्लौ परतः द्वित्वं भवति, अभ्यासस्य ऊर्ध्वत्वं, हलादिशेषः तृ इति जायते, अभ्यासस्य ऋगागमः तरितृ इति जायते खलु। शत्रु इति आदेशः भवति, तरितृ अत् यण तरित्रत् इति शब्दः अत्र सिद्धः भवति। नुमागमः प्राप्तः भवति, तस्य नाभ्यस्ताच्छतुः इत्यनेन निषेधः भवति। समीचीनम् इति कश्चन विशेषः प्रकृते भवति। ततः अग्रिमः शब्दः भवति
सरीसृपतं भवन्तः स्मरेयुः। सूत्रे अस्ति खलु सरीसृपतं। तत्र किं किं निपात्यते इति द्रष्टव्यं। मूले कथयति सृपेः शतरि नाम धातुः भवति सृप् इति धातुः भवति शत्रुप्रत्ययः। श्लौ शप् तस्य श्लुः द्वितीयैकवचने रीगागमः अभ्यासस्य न अभ्यासस्य रीगागमः भवति। सम्यक् श्लु इति भवति नाम अभ्यासकार्यादिकं सर्वं कृत्वा स सृप् अत् रीगागमः सरी सृपत् एवं खलु द्वितीयविभक्तेः एकवचने सरीसृपतम् इति प्रयोगः भवति। तद्वितीयविभक्तेः एकवचनमिति स्पष्टमेव तत्र मूले उक्तं वर्तते। अग्रे शब्दः साधनीयः वरीवृजत्। तत्र कथयति वृजेः शतरि श्लौ अभ्यासस्य रीक् वा न वा? वृजेः शतरि श्लौ अभ्यासस्य रीक् उदाहरणम् उक्तवान् वा न वा? न प्रायः नोक्तवान्। नाम तस्मिन् शब्दे इदम् अस्ति इति कथयन् अस्ति तावदेव। तर्हि कः अत्र शब्दः वरीवृजत् इति अस्ति। तर्हि वृजेः शतरि श्लौ अभ्यासस्य रीक् अर्थात् तदेव वृज् वृजी वर्जने इति धातुः भवति। वृज् लट् तस्य शतृ वृज अत् शपः श्लुः श्लौ इत्यनेन द्वित्वम् अभ्याससंज्ञा हलादिशेषः उत्तरपरत्वं व वृज अत् प्रभुसूत्रेण अभ्यासस्य रीगागमः वरी वृज अत् वरी वृजत् इति रूपं सिद्धं भवति। अग्रे अस्ति कः शब्दः साधनीयः मरीमृज्य इति खलु सत्यं मरीमृज्य। तदनन्तरम् अन्तिमः आगनीगन्ति। आदौ मरीमृज्य इति पश्यामः। तत्र किं कथयति मृजेर्लिटि णल् मृज धातोः लिट् भवति तस्य स्थाने णल् भवति। मृज लिटः स्थाने आदौ तिप् भवति तस्य स्थाने णल् भवति इति भावः। पुनः अभ्यासः आनेयः तद् कथं नाम लिटि परतः धातोः द्वित्वं भवति। लिट् धातुरभ्यासस्य हलादिशेषः उरुदत्वं भवति। रपरः पुनः हलादिशेषः भवति मृज अ इति जायते। ततः कथयति किम् अभ्यासस्य रुकः किम् अवशिष्यते ऋ इति अवशिष्यते। अतः मर् मृज इति अ रुक धातोश्च युक् इति एवं खलु धातोः च युगागमः एवं खलु। कित्वात् अन्तावयवः मर् मृज य आ छान्दसः प्रयोग इति कृत्वा तत्र उपधः वृद्धिः अत्र न भवति। अतः मृज्य इति प्रयोगः अत्र सिद्धः भवति। अस्य मन्त्रांशः तु अत्र न प्रकटितः दृश्यते। आगनीगन्ति इत्यस्ति खलु तत्र कथयति गमेराङ् पूर्वस्य आगम लटि श्लौ अभ्यासस्य चुत्वा भावः नीगागमश्च वक्ष्यन्ति वेदागनीगन्ति करणम् अस्य एकम् उदाहरणं दत्तं। सम्यक् आङ् गम् ति शप्शपः श्लुः द्वित्वम् आगगन्ति अभ्यासस्य नीगागमः आगनीगन्ति अनुस्वारस्य परसवर्णादिकं कृत्वा आगनीगन्ति इति तिपि परतः अयं प्रयोगः अत्र विशेषेण भवति। सम्यक् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अध्यायस्यास्य सूत्रद्वयमवशिष्यते तद्वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्महर्षिभिरहर्तिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। एवञ्च वैदिक्यां प्रक्रियायाम् अष्टमस्य अस्य अध्यायस्य अस्माकं क्रमे एषः
पञ्चमः पाठः सम्पन्नतां गतः। अग्रिमं सूत्रमादाय अग्रिमपाठे उपस्थिताः भविष्यामः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।